सर्वेभ्यः नमस्कारः। येनाक्षरसमां नाचमधिकं यमहेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन भूताखिलपुंसां विमलैः शब्दवारिभिः समश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्म्योनित्यजम्। अथ सप्तमोऽध्यायः। साई स्मृति अस्ति वा? साई स्मृति श्रूयते वा? आं महोदय श्रूयते। साई स्मृति भवत्याः ध्वनिः बहु मन्दा अस्ति। Your voice is not audible properly. साई स्मृति श्रूयते वा? इदानीं श्रूयते। अनुवदतु। अथ सप्तमाध्याये प्रथमः पादः। सप्तमाध्याये प्रथमः पादः। अथ सप्तमाध्याये प्रथमः पादः। युवोरनाकौ युवोरनाकौ आयनेयीनीयः खडखचघां प्रत्ययादीनाम् आयनेयीनीयः खटखजघां प्रत्ययादीनाम् आयनेयीनीयः खटखजघां प्रत्ययादीनाम् झोन्तः झोन्तः अदभ्यस्तात् अदभ्यस्तात् आत्मनेपदेष्वनतः आत्मनेपदेष्वनतः शीङोरुट् शीङोरुट वेत्तेर्विभाषा वेत्तेर्विभाषा बहुलं छन्दसि बहुलं छन्दसि अतोऽभिस ऐस् अतोभिस ऐस् बहुलं छन्दसि बहुलं छन्दसि नेदमदसोरकोः नेदमदसोरकोः टाङसिङसामिनात्याः ताङ्गसिंहसामिनात्स्याः ङेत्यः ङेर्यः सर्वनाम्नस्मै सर्वनाम्नस्मै ङसिञोऽस्मात्मिनौ न्यसिञोऽस्मात्स्मिनौ पूर्वादिभ्यो नवभ्यो वा पूर्वादिभ्यो नवभ्यो वा जसषि जसषि औङ आपः औङ आपः नपुंसकाच्च नपुंसकाच्च जश्यसोषिः जश्यसोषिः अष्टाभ्य औष् अष्टाभ्य औष षड्भ्यो लुक् षड्भ्यो लुक् स्वमोर्नपुंसकात् स्वमोर्नपुंसकात्
अतोम् अतोम् अद्डतरादिभ्यः पञ्चभ्यः अड्डतरादिभ्यः पञ्चभ्यः अद्दड अद्दटरा अद्दटतारि अद्डतरादिभ्यः पञ्चभ्यः अद्दटरादिभ्यः पञ्चभ्यः अद्दटदा अद्दटतारिभ्यः पञ्चभ्यः अद्डतरादिभ्यः अद्दटतरादिभ्यः पञ्चभ्यः अदड्ड इत्यपि मास्तु अद्डतरादिभ्यः पञ्चभ्यः अद्दटतरादिभ्यः पञ्चभ्यः अद्दटतरादिभ्यः पञ्चभ्यः नेतराच्छन्दसि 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 युष्मदस्मद्भ्याङ्मसोष युष्मदस्मद्भ्याङ्गसोष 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 ङे प्रथमयोरम् ङे प्रथमयोरम् शतोन शसोन शसोन भ्यसोभ्यम् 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 पञ्चम्या अत् पञ्चम्यात् पञ्चम्यात् एकवचनस्य च एकवचनस्य च साम आकम् साम आकम् आत औणलः आत औणलः तुह्योस्तातङ्गाशिष्यन्यतरस्याम् तुह्योस्तातङ्गाशिष्यन्यतरस्याम् विदेशतुर्वसुः विदेशतुर्वसुः समासेनं पूर्वेक्त्वोल्यप् समासेनैपूर्वेक्त्वोल्यप समासेनैपूर्वेक्त्वोल्यप त्वापिच्छन्दसि त्वापिच्छन्दसि सुपां सुलुक् पूर्वसवर्णाध्येयाडाड्याजाजालः सुपां सुलुक् पूर्वसवर्णाच्छेयाडाड्यायाजालः सुपां सुलुक् पूर्वसवर्णाच्छेयाडाड्यायाजालः अमोमश् अमोमश् लोपस्त आत्मनेपदेषु लोपस्त आत्मनेपदेषु ध्वमोद्ध्वात् त्वमोद्ध्वात् यजध्वैनमिति च यजध्वैनमिति च तस्य तात् तस्य तात तप्तनप्तनथनाश्च तप्तनप्तनथनाश्च इदन्तोमसि इदन्तोमसि क्त्वोयक् त्वोयक इष्ट्वीनमिति च इष्ट्वीनमिति च स्नात्यादयश्च स्नात्व्यादयश्च आज्यसे रसुक् आर्जसे रसुक अश्वक्षीरवृषलवणानामात्मप्रीतौ क्यचि
अश्वक्षीरवृषलवणानामात्मप्रीतौ क्यचि अश्वक्षीरवृषलवणानामात्मप्रीतौ क्यचि आमि सर्वनाम्नस्तुट् आमि सर्वनाम्नः सुट त्रेस्त्रयः त्रेस्त्रयः ह्रस्वनद्यापोनुट् ह्रस्वनद्यापोनुट षट्चतुर्भ्यश्च षट्चतुर्भ्यश्च श्रीग्रामण्योश्छन्दसि शीघ्रामण्योश्छन्दसि गोः पादान्ते गोः पादान्ते इदितो नुम् धातोः इदितो नुम् धातोः शेमुचादीनाम् शेमुचादीनाम् मस्जिनशोच्छलि मस्जिनशोर्झलि रथिजभोरचि रथिजभोरचि नेट्यलिटिरथेः नेट्यलिटिरथेः रभेरशप्लिटोः रभेरशब्लिटोः लभेश्च लभेश्च आङोयि आङोयि उपात्प्रशंसायाम् उपात्प्रशंसायाम् उपसर्गात् खल्घयोः उपसर्गात् खल्घयोः न सुदुर्भ्याम् केवलाभ्याम् सुदुर्भ्याम् केवलाभ्याम् विभाषा चिण्णमुलोः विभाषा छिन्नमुलोः उगिरचाम् सर्वनामस्थाने धातोः उगिदचाम् सर्वनामस्थाने धातोः युजेरसमासे युजेर समासे नपुंसकस्य झलतः नपुंसकस्य झलचः इकोचि विभक्तौ इकोचि विभक्तौ तृतीयादिषु भाषितपुंस्कम् पुंवद्गालवस्य तृतीयादिषु भाषितपुंस्कम् पुंवद्गालवस्य तृतीयादिषु भाषितपुंस्कम् पुंवद्गालवस्य अस्थिदधिसख्यक्ष्णामनमुदात्तः मनमुदात्तः मनमुदात्तः अस्थिदधिसख्यक्ष्णामनमुदात्तः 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 धन्यवादाः स्नेह अस्ति वा आमस्मि महोदय। अनुवदतु छन्दस्यपि दृश्यते छन्दस्यपि दृश्यते ईचद्विवचने ईचद्विवचने नाभ्यस्ताच्छतुः नाभ्यस्ताच्छतुः
वानपुंसकस्य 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 आच्छीनत्योर्नुम् आच्छीनद्योर्नुम् शप्ष्यनोर्नित्यम् शप्ष्यनोर्नित्यम् सावनडुहः सावनडुहः दृक्स्ववस्वतवसाञ्छन्दसि दृक्स्ववस्वतवसाञ्छन्दसि दिव औत् दिव औत् पथिमथ्र्युभुक्षामात् पथिमथ्र्युभुक्षामात् इतोत्सर्पनामस्थाने इतोत्सर्वनामस्थाने थोन्थः थोन्थः भस्यटेर्लोपः भस्यटेर्लोपः पुंसोऽसुं पुंसोऽसुं गोतोणित् गोतोणित् नलुत्तमो वा नलुत्तमो वा सख्युरसम्बुद्धौ सख्युरसम्बुद्धौ अनंसौ अनंसौ ऋदुषनत्पुरुदं सोनेहसाञ्च ऋदुषनस्फुरुदं सोनेहसाञ्च त्रिज्वत्क्रोष्टुः त्रिज्वत्क्रोष्टुः स्त्रियाञ्च स्त्रियाञ्च विभाषा तृतीयादिष्वचि विभाषा तृतीयादिष्वचि चतुरनडुहोरामुदात्तः चतुरनडुहोरामुदात्तः अंसंबुद्धौ अंसंबुद्धौ ऋत इद्धातोः ऋत इद्धातोः उपधायाश्च उपधायाश्च उदोष्ठ्यपूर्वस्य उदोष्ठ्यपूर्वस्य बहुलं छन्दसि बहुलं छन्दसि युवोरष्टाभ्यो लोपोरधिशप्स्यनोरुपधायास्त्रीणि युवोरष्टाभ्यो लोपोरधिशप्स्यनोरुपधायास्त्रीणि इति पाणिनीयसूत्रपाठे सप्तमाध्याये प्रथमः पादः इति पाणिनीयसूत्रपाठे सप्तमाध्याये प्रथमः पादः इति पाणिनीयसूत्रपाठे सप्तमाध्याये प्रथमः पादः Now, those who have not chanted in the previous session, only and who wants to chant today, kindly raise your hand. I will first lower everyone's hands. Just a second. Those who have not chanted in the previous session, previous week or the week before that, those who have not chanted, kindly raise. There were a couple of people who had not at all chanted even once. I see that few of you have already raised, but you have chanted. I repeat again, those who have not chanted till today, those who have not got a chance to chant, kindly raise your hand.
Still, many of you have already chanted as far as I remember. Namaste Mahodaya. Namaste, who is this? Mama nama Amritavalli. Yes. Aham the forum na paditavati. And now would you like to chant? Yes. You can start. Kati pariyanta? 20. Number? Vimshati Pariyanta. Aramam karomi va? Yuvoranakau आयनेयनीय पडकच्छगां प्रत्ययादीनां जोन्तः अदप्यस्यात् आत्मनेपदेष्वनतः क्षीणो रुट् नेक्स्ट वेत्तेर्विभाषा बहुलं छन्दसि अतो विसह ऐस् बहुलं छन्दसि नेदमदसोरहोः टाङ् टाननिस टान Tang, asing, atang. टाङ् असिङ्गन् स्वामिनास्याः नेर्यः सर्वनाम्नस्मै नसिंयोः स्मात्स्मिनौ पूर्वादिभ्यो नवभ्यो वा जसषि औन आपः नपुंसका च जशसोषि Jashatoshi. Uttamam. Samyuktam. धन्यवादः Shyamala Bhagini. अष्टाभ्य औष षड्भ्यो लुक सर्वना स्वमोर्नपुंसकात् अतोम अद्दरददादिभ्यो पंचभ्यः Adjataradithyah panchabhyah. अद्दतरादिभ्यः पंचभ्यः नेतराच्छन्दसि युष्मदस्मभ्यां नसोष ने प्रथमयोरं शसोन व्यसोभ्यं पंचम्या अत एकवचनस्य च साम आकं तुह्योस्ताडङ्गाश् Ata au. You missed. ओके आत औणलः तुह्योस्तातङ्गाशिष्यन्यतरस्यां विदेशतुर्वसुः समासेन पूर्वोक्तो यप त्वापि छन्दसि सुपां सुलुक पूर्वसवर्णो छेयाडाड्याया जालः अमोमश Uttam. Dhanyavadaha. Samyuktam. Ayan, you had already chanted, right? Ayan. Namaste Mahodaya. No, I didn't. In the previous week, didn't you chant? I actually asked for one pronunciation clarification. of Oh, is the it okay? I thought you chanted. Okay. You can start from 40. Can I actually, I have memorized till 21. So can I do it without from memorization? Can I recite it? Then I will come back to you later. First, I will okay. finish with 2 others. Then I will come. Sure. Okay. Janaki Rajaram. नमस्ते महोदय Namaskar. लोपस्त आत्मनेपदेषु ध्वमोध्वात् यजद्वैनमिति च तस्य तात तप्तनप्तनतनाच्च इदन्तोमसि त्वो यक्
what is that word? Ishtveenam. Ishtveenam. Ah, Ishtveenam iti cha. Ishtveenam iti cha. Ishtveenam iti cha. There's no dirgha there. Ishtveenam iti cha, not nam iti. Okay. Ishtveenamiti cha snatvyadayascha आज्यसेरसोक अश्वक्षीरवृषलवणाना लवणानामात्मप्रीतौ क्यचि आमी सर्वनां न सुट त्रेस्त्रयः नद्यापो नुट षट्चतुर्भ्यश्च श्रीग्रामण्योश्छन्दसि गोः पादान्ते इदितो नुं धातोः शेमुचादीनां मश्चिनशोर्जली रधिजभोरचि उत्तमं, सम्यक्, धन्यवादाः. नेक्स्ट् शारदा भगिनी. महोदय नमस्ते. नमस्कारः. रधिजभोरचि नीचलिटि रथेः रभेरशब्दिलिटोः लभेश आङ्गो इ उपात् प्रशंसायाम् उपसर्गात् खल्घयोः न सुदुर्भ्यां केवलाभ्यां विभाषा चिन्मुलोः विभाषा चिन्नमुलोः उगिदचां सर्वनामस्थाने धातोः इजोरसमासे नपुंसकस्य झलचः इकोचि विभक्तौ तृतीयादिषु भाषितपुंस्कं पुंवद्गालवस्य अस्थिदधि सख्यक्षण्माननुदात्तः अस्थिदधि सख्यक्षण्माननुदात्तः मनगुदात्तः छन्दस्यपि दृश्यते ईच द्विवचने नाभ्यस्ताच्छतुः नाभ्यस्तचतुः वानपुंसकस्य आचीननयोर्नुं धन्यवादः. नेक्स्ट सुधा कृष्णन. हरि ओम्. सावनदुःखः स्वस्वासां छन्दसि. पुनः स्वस्वरस्वसां छन्दसि. सम्यक् न श्रूयते, पुनः वदतु. दृक् स्ववत् स्वतवसाम्. ओके. स्वभवस्थावसाम्. दृक् स्ववस् स्वतवसाम्. दृक् स्ववस्वतवसां छन्दसि. It is not swavavas. If you are telling swavavas, you are telling three there is only two. Swavas. Okay, if you are facing difficulty, read this hyphenated version. Drik swavas swatavasam. दृक् स्ववस्वतवसां छन्दसि. उत्तमं. तावदेव. दिव औतः. दिव औत्. दिव औत्. पथिमत्
मतिमत्स्युभिक्षमात् पथिमत्रिभुक्षामात् मतिमत्स्युभिक्षामात् इतोत्सर्वनामस्थाने भोऽन्तः भस्य टेर्लोपः पुंसोऽसुङ्गः पुंसोऽसुं पुंसोऽसुं गोतो नळुत्तमो वा सव्यु धन्यवादः भगिनि धन्यवादः सम्यक् उक्तम् नेक्स्ट् सुजाता भगिनी सुजाता नमस्ते महोदय नमस्कारः फ्रम् वेर् नरोत्तमो वा नलुत्तमो वा सख्युरसम्बुद्धौ अनङ्सौ रुदुशनस्फुरुदंसो नेहसाञ्च त्रिज्वत्प्रोष्टुः स्त्रियाञ्च विभाषा तृतीयादिष्वचि चतुरनडुहोरामुदात्तः संबुद्धौ ऋत इद्धातोः उपधायाश्च उदोश्च पूर्वस्य बहुलं छन्दसि युवोरष्टाभ्यो लोपोरधिशप्ष्यनोरुपधायास्त्रीणि इति पाणिनीयसूत्रपाठे सप्तमाध्याये प्रथमः पादः उत्तमं सम्यक् धन्यवादाः नेक्स्ट् अयान् Namaste Mahoday. नमस्कारः Yeah, can you not share the screen? Is it possible? That is, others would be practicing by seeing the screen. Maybe you can close your eyes Close your or eyes. turn away. Okay. Can I start? You can start now. अथ पाणिनीयसूत्रपाठे सप्तमाध्याये प्रथमः पादः युवोरनाकौ आयने यः खडखचकं प्रत्ययाधीनं जोन्तः अधप्रस्तात् आत्मनेपदे सनतः शीङोरुट वृत्तिर्विभाषा शीङोरुट वृत्तिर्विभाषा बहुलं छन्दसि अतोऽभिस ऐस् बहुलं छन्दसि नीदमादलोरको अष्टाङ्गसिंहसामिनत्स्याः गेर्यः सर्वनाम्नस्मै गसिंयोस्मत्स्मिनौ पूर्वदित्यानवभ्युवा जशषि औङ आपः नपुंसकाच्य जशषुषिः अष्टाभ्य औषः औष औष अष्टाभ्य औष so aush it is either aush or aush. Don't tell ausha. If you're telling ausha, you're telling basically the purna. Akara is coming, right? So either stop at astabhya aush or aush. Aush is okay. Ausha is not required. Ashtabhya aush. Okay. One suggestion. Wherever we have the kakagaganga, there a little gakara is heard. It is nothing yo nga. There's no ga there. Nothing yo smat minau. Practice that. The rest is okay. Yeah, chanted very well. Dhanyawadaha.
Okay. Those who have chanted, kindly lower your hand. Sandala Bhagini. Sandala Padmavati Bhagini. Mute. अष्टाभ्य औष षड्भ्यो लुक् स्वमो नपुंसकात् अतो दतरादिभ्यः पञ्चभ्यः नेतारच्छन्दसि नेतराच्छन्दसि युष्मदस्मभ्यां नसोष ने प्रथमयोरं सशोन भ्यसोभ्यं पञ्चभ्या अत् एकवचनस्य च पञ्चम्या अत् एकवचनस्य च साम आकम् अत औणलः आत औणलः तुक्योस्तातन्नाशिष्यान्यतरस्यां विधेश्चतुर्वसुः समासेनन् पूर्वे क्वो ल्यप् त्वापि छन्दसि सुपां सुलुक् पूर्वसवर्णाश्चेयाडाढ्याया जालः आमोमश् लोपस्त अमोमश् लोपस्त धन्यवाद महोदय. सम्यक् उत्तमं. प्रसन्ना भगिनी. नमस्कारः महोदय. नमस्कारः. लोपस्त आत्मनेपदेषु त्वमोऽध्वात् यजद्वैनमति च तस्य तात तप्तनप्तनथनाश्च इदन्तोमसि त्वोयक इष्ट्वीनमिति च स्नात्व्यादयश्च आज्यसेरसुक् अश्वक्षीरवृषलवणानामात्मप्रीतौ आमि सर्वनाम्नः सुट् त्रयस्त्रयः ह्रस्वनद्यापो नुट् षट्चतुभ्यश्च श्रीग्रामण्योश्छन्दसि गोःपादान्ते विदितो नुं धातोः क्षेमुचादीनां मस्जिनशोज्झलि रदिजफोरचि नेचलिटि रथेः. धन्यवादः. नेक्स्ट अखिला भगिनी. अखिला भगिनी. अखिला भगिनी. Namaste Mahodaya. नमस्कार. I want to chant from 1 to 40. I have memorized Mahodaya. 1 to 40, yeah? Yes, Mahodaya. Okay, then just wait for 2 minutes. I will ask. Subbalakshmi. नमस्कारः महोदय. नमस्कारः. रथिजभोरचि नेट्यलिटिरथेः लभेरशप्लिटोः लभेश्च आङ्गोयि उपात् प्रशंसायाम् उपसर्गात् खल्घयोः न सुदुर्भ्यां केवलाभ्यां विभाषाचिह्नमलोः उगिदचां सर्वनामस्थाने धातोः युजेरसमासे नपुंसकस्य झलचः इकोचि विभक्तौ तृतीयादिषु भाषितपुंस्कं पुंवद्गालवस्य अस्थिदधि सख्यक्ष्णामनुदात्तः छन्दस्यपि दृश्यते ईचद्विवचने नाभ्यस्ताच्छतुः वा नपुंसकस्य आच्छीनद्योर्नुं शप्ष्यणोर्नित्यं धन्यवादः. धन्यवादः. सम्यक् उत्तमं. धन्यवादाः. नेक्स्ट लंका सूर्यकान्त. नमस्ते महोदय. नमस्कारः. शप्ष्यनोर्नित्यं सावनडः
दुःस्ववस्ववस्वत वसां छन्दसि दिव औतु अधिमध्युभुक्षायां मुक्षामात् इतोत् सर्वनामस्थाने थोऽन्तः भस्यते लोपः पुंसोऽशुं गोतो नित् नलोत्तमो वा सख्युरसं बुद्धौ अनङ्गसौ रुदुशनस्फुरंसो नेहसां च तृज्वत् स्त्रियां च विभाषा तृतीयादिष्वचि चतुर्नडुः रामुदात्तः संबुद्धौ रोत इद्धातोः उत्तमं समयोक्तं धन्यवादाः Anyone else who has not chanted in the previous session? Oh, okay. Last 3 sutras are remaining. I will only chant. Upadhayashcha udoshyapurvasya bahulan chandasi. Come back again. Anyone who has not chanted in the previous classes? Just a second. Those who have chanted, kindly don't raise your hand. Previous sessions, not just, I'm not talking about singular sessions. Last 3 classes, if you have not chanted, kindly raise your hand. And if you want to chant now. Subbalakshmi, just now you chanted. So I lower your hand. And Devrata, just wait for 2 minutes. Akhila Bhagini, you got a chance. Akhila Bhagini. Akhila Bhagini. Sure. No, no, अदेव वदामि अहम् एवं वा षष्टिपर्यन्तं वक्तुं शक्नोमि वा 1 to 60 केवलं 20 अथ पाणिनीयसूत्रपाठे सप्तमाध्याये प्रथमः पादः युगोरनाकौ आयनेयीनीयः ढ घ थ घां प्रत्ययादीनां धौतः अदभ्यस्तात् आत्मनेपदेष्वनतः शीङोरुट् वेत्तेर्विभाषा बहुलं छन्दसि अतोभिस ऐस् बहुलं छन्दसि नेदमदसोरकोः टाङसिङसाम् इनात्स्याः ङेर्यः सर्वनाम्नस्मै ङसिञोऽस्मात् इनौ पूर्वादिभ्यो नवभ्यो वा जसषि औङ आपः नपुंसकाच्च जश्शोषिः अष्टाभ्य औष् धन्यवादः धन्यवादः someone had asked that you had memorized 1 to 40. Who was that? I forgot the name. Can you raise your hand? One person told I have memorized 1 to 40. Akhila Bhagini. Mahodaya. Oh, you had only told, is it? Yes, Mahodaya. Okay. धन्यवादः उमा सुंदरी भगिनी Namaste Mahodaya. This is the first time I am attending the class. Oh, very good. This is the you can start from 21. Astabhya aush
अष्टाभ्य औष अष्टाभ्य औष षड्भ्यो लुक् स्वमोर्न not audible meaning. पंचभ्यः नेतरा छन्दसि युष्मद्. You can chant only once, but not a problem. युष्मद् अस्मभ्यां Nasosh. गशोस् Not ga. Nasosh. गशोस् शशोन. Your voice is breaking, I guess. I'm not able to hear you properly. ये प्रथमयोरं शशोन भ्यसोभ्यं पंचम्या अत् एकवचनस्य च साम आकत् आत औनलः साम आकम् आत औनलः तुष्योतातं असिषि अन्यतरस्यां विदेह चतुर्वसुः समासेन पूर्वे त्वः ल्यप् ल्यप् त्वापि छन्दसि सुपांसु लुक् पूर्वसवर्ण आतिशे या जालः अमोमश् लोपस्थ आत्मनेपदेषु त्वमोध्वात्. धन्यवादः महोदय. धन्यवादः. श्रीरञ्जनी मोहन रामन. नमस्कार. नमस्कार. लोपस्थ आत्मनेपदेषु ध्वमोध्वात् त्यजद्वैनामिति च तस्य तप्तनप्त नतनश्च इदन्तो मधि त्वत्वोय इष्ट्वीनमिति इष्टीनमिति च स्वाख्यादस्यश्च अज्जसेरसुक् अस्वक्षीरवृषलवणानाम् आत्मप्रीतौ क्यचि आमिसर्वनाम सुध त्रयः ह्रस्वनाद्यो नापोनुत् ह्रस्वनत्यापोनुत् चतुर्भ्यश्च श्रीग्रामण्यो छन्दसि गोपादान्ते इदितो नुं धातोः शेमुचादीनां मज्जिनसोर्जलि रदिजभो रचि. धन्यवादः भगिनी. समयः उक्तम्.
So anyone else was not chanted till today and was who wants to chant today? Kindly raise your hand. Ramadevi or Ramadevi? Ramadevi, I guess. Ramadevi Bhagini. Ramadevi Damaraju. Yes, sir. From where I have to chant? 61. 61. Just a minute. रधिजभो रचि नेट्य लिटि रधेः रभेर शब्लिटोः लभेश्च आगोयि उपात् प्रशंसायाम् उपसर्गात् खल्घो नोः नासुदुर्भ्यां केवलाभ्यां नासुदुर्भ्यां केवलाभ्यां Don't tell na. Nasudurभ्याम. नसुदुर्भ्यां केवलाभ्यां विभाषा चिन्नमूलोः उगदिचां सर्वनामस्थान उगिदचां सर्वनामस्थाने धातोः युजेर समासे नपुंसकस्य झलचः इकोचि विभक्तौ तृतीयादिषु भाषितपुंस्कं पुंवद्गालवस्य अस्ति दधि सक्त्यक्ष्णामन दुदात्तः Nangu datta. Nga. This is not do. It is very difficult for me to pronounce Kavargasya fifth letter. That's why I pronounce it as Ga with nose, nasal sound. So what you need to do is tell the Kavarga letters. Ka, ka, ga, gha. The fifth letter should be just from your nose. That's it. Nga. No. Ha. You have to practice that. It shouldn't be ga shouldn't come or ka shouldn't come. Nga. No. I will practice later, sir. Okay. छन्दस्यपि दृश्यते ईचद्विवचने नाभ्यस्ताच्छतुः वा नपुंसकस्य आच्छिनद्योर्नुं शप्ष्य धन्यवाद सम्यक् भरणेश्वरी भगिनी नमस्ते जी नमस्कारः Start from 81. जप्ष्यनोर्नित्यं सावनहुम् अह Savanaduhaha. So here it is do. Okay. Savanaduah Driksvavas Vadavasam Chandasi Diva out Padimat Yubhushyamat Idhot Sarvanamastane Tontaha Pasyaterlopaha Pumso Sunga Goto Nita Naluktamovam Sakyurasambudhau Anangasau Ridushanaspuradhamso Nehasam cha Trijvakroshtuhu Striyam cha Vibhasha Tritiya Dishvachi Chadura Nahur Tora Mudhat
संबुद्धौ ऋत इद्धातोः उपधायाक्ष उदोष्ट च पूर्वस्य बहुलं छन्दसि युवोर अष्टाभ्यो लोपोरतिशप्स्यनोर् उपधायास्त्रीणि इति पाणिनीयसूत्रपाठे सप्तमाध्याये प्रथमः पादः। धन्यवादः। धन्यवादाः. So Devavrata and Sri Vidya, I will ask next class. Today we are already exceeding the time. So now we have last 4 minutes. Any questions? If you have any questions, kindly raise your hand. I will first lower your hand. If you have any questions, raise your hand. And Devavrata, you have a question? Mahodaya, I'm just not understanding how to pronounce 37 and 67. 37. So what is the difficulty you are facing here? Which should we chant a samase and nai purve or something else? So the basic question is how to chant this, right? Yes, Mahodaya. So it is samase nan purve, cha cha ja ja nya nya. While pronouncing nya, many of us tend to tell ya or the ya along with nasal, that is nya. The sound here should be nga, nga. What you should do is touch the tongue, the penultimate portion of the tongue, last, just before the tip, whatever that part is there, that part of the tongue should touch the palate. So just observe how you pronounce cha, cha, ja, ja. So the portion of the tongue which is just behind the tip of the tongue is touching the palate. So palate is the upper part inside. So there, if you see cha, cha, ja, ja. Similarly, when you are telling nya, the tongue, the same portion of the tongue should touch along with the nasal sound. Nya, cha, cha, ja, ja, nya. And the tongue should touch completely. The contact between the tongue and the palate should be there. In ya, what you do is you don't touch it properly. That is, you just slightly touch the tongue with the palate. So that is ya. So for nya, cha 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 nya, you are touching the tongue entirely in the sense the contact is full contact. So that is how you need to practice. Samase nan purve, nan. Okay, Madhya. That is the sound. So if you listen to the audio, you will get a better idea. So here in ashtaday.com or in our product also, you can listen to it. So next is 67, right? Yes, Madhya. So this is easy one. Hal bhayo nya, basically. There also it is nya. Cha cha ja ja nya. Hal bhayo. Okay, Madhya. With practice this will come. So in the second adhyaya also we had few sutras. The second adhyaya, second pada. Nan isha tatrita testi. So there also we had that. Yes, Madhya. In many places you have to practice. Okay, Madhya. Dhanyawada. Dhanyawada. Ayan Mahodaya, any question? Mahodaya, in Sutra number 25, so it is like you were telling about the pronunciation of the nasal form of Kavarga. So is it nga
Is it ga, nga, gasingyo? Wait, 25, yeah? Yeah. No, 15. Sorry. 15. Yeah. Ngasingyos matmino. Ngasingyos. Correct. Singyo smatsmino. Ngasingyos. So it will start from Kanthasya and then it will go through the Nasika, right? Actually, both the places act simultaneously at one instance only. Okay. It is not first Kantha, then nose. It is not like that. Both nasal and the Kanthya, the throat region, both act simultaneously. That is nga. It is not nga or the nga is not the sound. Nga. Both should be correct. Ngasingyos matsmino. Okay. Maude. Dhanyavadah. We'll take last two questions. Subbalakshmi Bhagini. महोदय कृपया एकवारं 75तमं सूत्रम् उच्चारणं वदति वा? अस्ति दधि सक्त्यक्ष्णाम् अनङ्गुदात्तः. अस्ति दधि सक्त्यक्ष्णाम् अनङ्गुदात्तः. सक्त्यक्ष्णाम् अनङ्गुदात्तः. सक्त्यक्ष्णाम् अनङ्गुदात्तः. So there anangudattah mastu. Anangudattah. अनङ्गुदात्तः. Anangudattah. Dirghaha nasti, dvitvam api nasti. Don't stress there. Anangudattah. अनङ्गुदात्तः. It is not anangudattah. Anangudattah. अनङ्गुदात्तः. So how you are telling is anangudattah. That is basically you are telling two ngakaras. Here you are adding one more nga here. So this is not the pronunciation. It is just the asti dadhi sakshna manangudattah. Manangudattah. So here don't stress. Manangudattah iti nasti. अस्ति दधि सक्त्यक्ष्णाम् अनङ्गुदात्तः. Still that dvitva is coming. It is not anangudattah. Anangudattah. Light stress should not be given. Light. Correct. For ngakara, stress shouldn't be there. Anangudattah. Anangudattah. अनङ्गुदात्तः. अस्तु महोदय. धन्यवादः. Dhanyavadah. Muttalakshmi Bhagini. This is the last question. We'll end the class with this question. Muttalakshmi Bhagini. नमस्ते आचार्य. भवान् उक्तवान् आसीत् मम प्रश्नस्य कृते क्लास् मध्ये वक्ष्यसि. एतस्यां कक्षायाम् इति नोक्तम्. अत्र चिन्ता नास्ति. प्रश्नः कः? द्वित्वं कुर्वन्ति वा अथवा अर्धमात्रा विरामः एव तत्र इदानीम् उदाहरणार्थम् अत्र द्वित्वमेव नाम नकारद्वयम् अर्धमात्रविरामः इव श्रूयते, परं वस्तुतः नकारद्वयमस्ति. झोन्तः झोन्तः न्तः. That n is having two nakaras. Jontah. Adabhyastat. Adabhyastat. So dvitvam, it is dvitvam. There is no, for beginners we tell give a pause there or stress there. Use multiple terms not to confuse them, but actually it is two nakaras. But if you're, that is two letters, doubling of the letters. So how to pronounce this? Jontah adabhyastat.
that is the pronunciation. But एकम् अपरम् अपि प्रश्नः आसीत् पृच्छतु. आत औ नलः तत्र नलः मूर्धन्य तथा दन्तव्य वक्तुं किञ्चित् कष्टं भवति. आद औ नलः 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 where are you facing this? Now and when you want to tell it together, it's easy to tell nalah because there that la is murdhanya. It is just the exercise of the tongue. So in nalaha, what you are doing is first you are touching the tongue, with the teeth portion. That is just the upper part of the teeth. Then you are holding the tongue. Nalaha. But here the reverse should be done. First you have to hold na, then straighten the tongue to touch the teeth. Nalaha, nalaha. धन्यवाद. It is just a reverse practice. Nalaha, nalaha. With practice you will get. You have to practice that. The tongue should be practiced to straighten out immediately after you hold the tongue. धन्यवाद. एतेन वयं विरमामः. धन्यवादाः. अग्रिमकक्षायां गुरुवासरे बृहस्पतिवासरे पुनः मेलिष्यामः. स्वस्ति प्रजाभ्यः परिपालयन्ताः स्वस्ति प्रजाभ्यः परिपालयन्तां न्याय्येन मार्गेण महीं महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः सुखिनो भवन्तु. अग्रिमकक्षायां पुनर्मेलिष्यामः. धन्यवादाः.